श्रीगणेशाय नमः। अथ श्री अंगारक मंगल स्तोत्र विनियोगः। ओम अस्य श्री अंगारक स्तोत्रस्य विरूपांगिरस ऋषिः अग्निर्देवता गायत्री छन्दः भौम प्रीत्यर्थं जपे विनियोगः। अंगारकः शक्तिधरो लोहितांगोधरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद् रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायतीक्ष्णः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवां श्रीमंगल देवार्पणमस्तु। अंगारकः शक्तिधरो लोहितांगोधरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद् रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायतीक्ष्णः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवां श्रीमंगल देवार्पणमस्तु। अंगारकः शक्तिधरो लोहितांगोधरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद् रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः
सामगानप्रियो रक्त वस्त्रो रक्ताय तीक्ष्णः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवाम् श्रीमङ्गल देवार्पणमस्तु। अंगारकः शक्तिधरो लोहितांगोधरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृत् रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्ताय तीक्ष्णः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवाम् श्रीमङ्गल देवार्पणमस्तु। अंगारकः शक्तिधरो लोहितांगोधरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृत् रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्ताय तीक्ष्णः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च
तस्य ग्रहकृता ध्रुवाम् श्रीमङ्गल देवार्पणमस्तु। अंगारकः शक्तिधरो लोहितांगोधरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृत् रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्ताय तीक्ष्णः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवाम् श्रीमङ्गल देवार्पणमस्तु। अंगारकः शक्तिधरो लोहितांगोधरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृत् रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्ताय तीक्ष्णः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवाम् श्रीमङ्गल देवार्पणमस्तु। अंगारकः शक्तिधरो लोहितांगोधरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृत् रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्ताय तीक्ष्णः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः
नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवाम् श्रीमङ्गल देवार्पणमस्तु। अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृत् रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायतीक्ष्णः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवाम् श्रीमङ्गल देवार्पणमस्तु। अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृत् रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायतीक्ष्णः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवाम् श्रीमङ्गल देवार्पणमस्तु। अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो
महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायतीक्ष्णः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवाम् श्रीमङ्गल देवार्पणमस्तु। अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायतीक्ष्णः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवाम् श्रीमङ्गल देवार्पणमस्तु। अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायतीक्ष्णः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां
वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवाम् श्रीमङ्गल देवार्पणमस्तु। अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायतीक्ष्णः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम् वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवाम् श्रीमङ्गल देवार्पणमस्तु। अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायतीक्ष्णः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम् वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवाम् श्रीमङ्गल देवार्पणमस्तु। अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त
वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वानश्यति पीडा च तस्य ग्रहकृता ध्रुवाम् श्रीमङ्गल देवार्पणमस्तु। अंगारकः शक्तिधरो लोहितांगोधरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृत् रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वानश्यति पीडा च तस्य ग्रहकृता ध्रुवाम् श्रीमङ्गल देवार्पणमस्तु। अंगारकः शक्तिधरो लोहितांगोधरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृत् रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वानश्यति पीडा च तस्य ग्रहकृता ध्रुवाम्
श्रीमङ्गल देवार्पणमस्तु। अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृत् रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायतीक्ष्णः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवाम् श्रीमङ्गल देवार्पणमस्तु। अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृत् रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायतीक्ष्णः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवाम् श्रीमङ्गल देवार्पणमस्तु। अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृत् रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायतीक्ष्णः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य
यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवाम् श्रीमङ्गल देवार्पणमस्तु।